श्रीगुरुभ्यो नमः। श्रीलक्ष्मीरमणं नवमी गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारः लकारार्थनिर्णयः। इदानीं किं नाम परोक्षत्वम् इति प्रश्नः। लिट् लकारः भूते परोक्षे अनद्यतने कः लकारः? लिट् लकारः। भूते अनद्यतने परोक्षे। तदानीं प्रसंगात् कालः कतिविधः इति कालविषये विवरणं कृतं। किं नाम परोक्षत्वम् इति प्रश्नः कृतः। यतः क्रिया नाम अत्यन्तं परोक्षा एव, अतः परोक्षत्वम् इति व्यावर्तकत्वं तस्य नास्ति इति प्रश्ने किं नाम परोक्षत्वम् इति तस्य विवरणं कृतं। साक्षात् करोमि इति एतादृशविषयताशाली ज्ञानाविषयत्वं परोक्षत्वम्। तर्हि एतादृशज्ञानविषयत्वं प्रत्यक्षं निदागतम्। अवगतं वा? साक्षात् करोमि इत्येतादृशविषयताशाली ज्ञानविषयत्वं प्रत्यक्षत्वं प्रत्यक्षत्वं। तदनन्तरम् अन्यत् कृतम्। अन्यः प्रश्नः, ननु विवरणं त्वया दत्तं, परन्तु भाष्यविरोधः क्रिया नाम इयम् अत्यन्तम् अपरिदृष्टा इति उक्तं। तर्हि यदि अत्यन्तम् अपरिदृष्टा तर्हि सुतरां तावत् सा परोक्षा एव। तर्हि परोक्षत्वं व्यावर्तकं न भवति किल इति भाष्यविरोधः किल इति पृष्टं। तदानीं पुनः तस्य समाधानम् उक्तं। तस्य भाष्यस्य तात्पर्यम् इदं विद्यते। पिण्डीभूतत्वेन क्रियायाः अवच्छिन्नतया क्रियायाः किं न भवति? प्रत्यक्षत्वं न भवति, अपि तु अवयवशः तावत् तस्याः प्रत्यक्ष साक्षात् करोमि इति एतादृशविषयताशाली ज्ञानविषयत्वं तस्याः सम्भवत्येव इति समाधानं दत्तम्। पिण्डीभूतायाः क्रियायाः एव किं प्रत्यक्षत्वं न भवति, अवयवशः तावत् प्रत्यक्षत्वं भवति इत्येव भाष्यस्य तात्पर्यम्। एवं च भाष्यविरोधः नास्ति इति उक्तम्। तदनन्तरं तेन पृष्टं, तस्य भाष्यस्य एवमेव अर्थः इति कथं त्वया निश्चीयते? एवं केकरान्तिरिः भाष्यं किमस्ति? क्रिया नाम इयम् अत्यन्तम् अपरिदृष्टा पूर्वापरिभूतावयवा न हि पिण्डीभूता निदर्शयितुं शक्या इति विद्यते। सः किं वदति? अस्य भाष्यस्य एवमेव तात्पर्यम्, इदमेव तात्पर्यं। पिण्डीभूतत्वेन निदर्शयितुम् अशक्या क्रिया इति तस्मिन्नेव अंशे तस्य भाष्यस्य तात्पर्यं विद्यते। सर्वथा क्रिया अपरिदिष्टा इति कथने तात्पर्यं नास्ति इति उक्तं किल, कश्चन अवदत् किल, तं प्रति वदति। तथा अपि நீ எப்படி சொல்ற? तस्य भाष्यस्य एवमेव तात्पर्यम् इति कस्य किं प्रमाणीकृत्य त्वया उच्यते? पुरिञ्जदा அப்படின்னு கேட்டார். प्रष्टुः अयमाशयः वस्तुतः तद्भाष्यं सदा क्रिया अत्यन्तम् अपरिदृष्टा एव। अद् पिण्डीभूता वा भवतु अवयवे भूता वा भवतु, सर्वस्याः अपि क्रियायाः प्रत्यक्ष अविषयत्वमेव इत्येव तस्य भाष्यस्य तात्पर्यम् इति वक्तुं मम इच्छा विद्यते इति अयं वदति. அந்த ஆசயத்தில் அவன் கேட்குறான். அப்போ சொன்னார், இல்லடா पश्यतु, यत्र अस्माकं संशयः भवति, यत्र इत्युक्ते एकस्मिन् ग्रन्थे एकस्मिन् प्रदेशे अस्माकं संशयः भवति। एवं वा अर्थः अन्यथा वा अर्थः इति अस्माकं संशयः भवति। संशये सति किम् अस्माकम् अपेक्ष्यते? विनिगमकम् इति एकम् अपेक्ष्यते। विनिगमकं नाम अन्यतरसाधक प्रमाणम् इत्युक्ते अन्यतर यत्र संशयः अस्ति तत्र वयं किं वदामः? विनिगमकं नाम तद् यदा तावत् पक्षद्वयं विद्यते, उभयोः पक्षयोः मध्ये तत्र एकः अन्यतरः पक्षः साधुः इति तदर्थम् एकं प्रमाणं। तस्य तादृशप्रमाणस्य किं नाम? विनिगमकम् इति नाम। तत्र द्वौ पक्षौ इत्यनेन यदि यदा बहवः पक्षाः सन्ति तदानीं तेषां मध्ये अन्यतमस्य स्वीकारार्थं तत्र प्रमाणं किञ्चित् अवगतं वा? एवमस्ति। अयं वदति
अस्यां भाष्यपङ्क्तौ संशयः कस्यां क्रिया नाम इयम् अत्यन्तम् अस्य भाष्यस्य तावत् सर्वथा क्रिया अपरिदृष्टा एव इति तस्मिन् अर्थे तात्पर्यम् उत अवयवशः प्रत्यक्षीकरणे एव किम् अविषयत्वं तस्याः इति तत्र तात्पर्यम् अवगतं वा इति संशयः तदानीं सः वदति किम् इति अवयवशः पिण्डीभूतायाः निदर्शयितुम् अशक्यत्वम् अवयवशः तावत् तत्र दर्शयितुं द्रष्टुं सा योग्या एव इति कश्चन वदति किल तस्य किं प्रमाणमिति अयं पृच्छति अवगतं वा सः वदति पश्यतु भाष्ये अन्यत्र एवं व्यवहारः विद्यते पश्य मृगो धावति इति एकं वाक्यं प्रयुक्तं विद्यते तत्र विचारः कृतः कः विचारः संक्षिप्य अहं वदामि इदानीं तस्मिन् दिने एव किञ्चिदिव अहम् उक्तवान् समर्थं भवतु पश्य मृगो धावति इत्यत्र पश्य इति एकं तिङन्तं मृगो धावति इति एकतिङ् वाक्यम् इति वाक्यस्य लक्षणम् उक्तं यस्मिन् अर्थे एकस्य तिङन्तार्थस्य प्राधान्यं विद्यते तादृश अर्थबोधकं वाक्यम् एकतिङ् वाक्यम् एकतिङन्तं वाक्यं शब्दप्रदय यदि अर्थः वक्तव्यः तर्हि यस्मिन् शब्दसमुदाये एकं तिङन्तं पदं विद्यते सः शब्दसमुदायः वाक्यम् अवगतं वा शब्दरीत्या अर्थरीत्या यदि वक्तव्यम् एकस्य तिङन्तस्य यः व्यापारः प्रधानः विद्यते तादृशव्यापारं प्रधानीकृत्य यदि एकः अर्थसमूहः स्यात् तादृश अर्थसमूहस्य बोधकं किमिति उच्यते वाक्यमिति उच्यते புரியுதா சப்தத்துக்கு கொஞ்சம் சொல்லி பாருங்க ரொம்ப சுலபந்தான விஷயம் தான் முதல்ல மனசில் அவகாகம் பண்ணுற வரைக்கும் கஷ்டமாக இருக்கும் ரொம்ப ஈஸியாக இருக்கும் एकतिङ् वाक्यं तर्हि पश्य इति विद्यते तर्हि तस्य त्वं पश्य त्वत्कर्तृकः दर्शनानुकूलव्यापारः त्वत्कर्तृकः चाक्षुषज्ञानानुकूलव्यापारः अवगतं वा त्वत्कर्तृकः मन्निष्ठप्रेरणाविषयः चाक्षुषज्ञानानुकूलः व्यापारः पश्य अवगतं वा एवञ्च इदम् एकं वाक्यं मृगो धावति मृगाभिन्नकर्तृकः वर्तमानकाल एकत्वविशिष्टमृगाभिन्नकर्तृकः वर्तमानकालिकः उत्तरदेशसंयोगानुकूलः गतिविशेषः व्यापारः एवञ्च इदम् अस्मिन् अर्थे तावत् व्यापारस्य प्राधान्यं तिङन्तार्थस्य प्राधान्यम् एवञ्च सामान्यतया यदि पश्यामः तत्र वाक्यद्वयम् इति वक्तव्यं परन्तु भाष्यस्य तादृश अर्थे तात्पर्यं नास्ति पश्य इत्युक्ते त्वं पश्य इत्युक्ते सः किम् ऊर्ध्वम् आकाशप्रदेशं पश्येद्वा तम् आकाशं प्रदर्शयति वा उन्निल्ल पार्राङ्गन अद् तथा न मृगो धावति इत्युक्ते मृगो धावति सिंहः धावति तदस्तु नाम किमर्थं तद् वदति कोपः भवति फलार्नो रानु ஏன்னா மான் ஓடினான்னு ஓடட்டா எனக்கு என்னடான்னு கேட்பான் அப்போ एवं च यः पश्य इत्युक्त्वा समनन्तरं मृगो धावति इति वदति तस्य कस्मिन् अर्थे तात्पर्यम् इति पार्रा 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 அவன் மேலே ஓடுறான் பாடுறா பாடுறா அந்த பக்கமாக வந்துட்டு இந்த பக்கமாக இறங்கி வரான் பாடுறா அவன் லேட்டாக வந்துட்டு அந்த பக்கம் வந்துட்டு பிரின்சிபால் திருவிழா இந்த பக்கமாக இறங்கி வரான் பாரு அப்படின்றான் இப்போ இது என்னன்னா இந்த பஷ்யன்றதுக்கு எங்கே அன்வயம் இந்த சம்பூர்ண ரெண்டாவது வாக்கியம் கர்மத்வேன அன்வயம் पश्य मृगो धावति इत्युक्ते धावन्तं मृगं पश्य इत्यर्थः पश्य मृगो धावति इत्युक्ते धावन्तं मृगं पश्य इत्यर्थः एवञ्च तादृश अर्थः एव अत्र विवक्षितः एवञ्च इदं च वाक्यं कुत्र प्रयुक्तं भाष्ये प्रयुक्तम् इदानीं पश्य इति शब्दः प्रयुक्तः मृगो धावति इति शब्दः प्रयुक्तः मृगनिष्ठं धावनं पश्य इत्युक्तं यदि क्रिया अत्यन्तम् अपरिदृष्टा दर्शन अविषया एव तर्हि मृगस्य धावनं पश्य इति धावनक्रियां विषयत्वेन कर्मत्वेन निश्चित्य तत्र दर्शनक्रियायां तस्य विषयत्वेन यः अर्थः अभिमतः सः तावत् अनन्वितः स्यात् कुत्र पश्य मृगो धावति इति वाक्येन अभिप्रेतः अर्थः अनन्वितः स्यात् इदमपि वाक्यं केन प्रयुक्तं भाष्यकारैः एव इदमपि वाक्यं प्रयुक्तं तर्हि उभयोः अर्थयोः यथा वा
परस्परं विरोध उभयोः इत्युक्ते क्रियानाम इत्यन्तं क्रियानामेयम् अत्यन्तम् अपरिदृष्टा इति अस्य पश्यमृगोधावती इति अस्य उभयोः अपि वाक्ययोः एककर्तृकत्वं विद्यते ஒரே भाष्यकारः பண்ணியிருக்கார் एवञ्च तयोः यथा वा विरोधः न स्यात् तथा अर्थः अस्माभिः वर्णनीयः यादृश अर्थवर्णने विरोधः परिहृतः स्यात् तादृशः अर्थः स्वीकर्तव्यः सः पुनः कीदृशः अर्थः इत्युक्ते एवम् उक्तवती इत्युक्ते पिण्डीभूतायाः तस्याः तावत् दर्शन अयोग्यत्वम् अवयवशः तावत् दर्शनयोग्यत्वम् इति एवं यदि अर्थः वर्ण्यते तदानीं पश्यमृगोधावती इत्यनेन पुरुषदा एवञ्च एतदेव विनिगमकम् संशय नास्ति किल अन्यथा पश्यमृगोधावती इत्यत्र तस्याः दर्शनकर्मता न स्यात् तस्याः इत्युक्ते क्रियायाः दर्शनकर्मता न स्यात् किमर्थं यदि क्रिया अत्यन्तम् अपरिदृष्टा तर्हि दर्शनविषयत्वं कथं न भवति परन्तु तथा एव भाष्यकारैः प्रयुक्तं तदनन्तरम् अन्यत् रहस्यं किञ्चित् वदामि इत्युक्ते तत्र किं कर्णे जपति इति नाटकेषु आगच्छति किल तद्वत् कर्णे इति ब्राकेट् मध्ये स्यात् रहस्यम् इत्यर्थः वस्तुतः रहस्यं वदामि व्यापाराविष्टानां क्रियानुकूलसाधनानामेव अत्र पारोक्ष्यं परोक्षत्वं प्रत्यक्षत्वम् इत्युक्ते वस्तुतः क्रिया कथम् अस्ति किं परोक्षा एव तत्र तस्याः प्रत्यक्षत्वं नास्ति परन्तु अत्र भवतु तदा क्रियायाः प्रत्यक्षत्वम् अस्ति वा परोक्षत्वम् अस्ति वा इति सः विषयः त्यज्यतां परन्तु अत्र इत्युक्ते सूत्रे परोक्षे तत्र परोक्षशब्देन क्रिया न अभिप्रेता अपि तु व्यापाराविष्टसाधनानां पारोक्ष्यमेव तत्र विवक्षितम् एवमर्थः भूते अनद्यतने परोक्षे नाम यदा क्रिया भूतकालिका विद्यते यदा क्रिया अनद्यतना विद्यते यस्याः क्रियायाः साधनानि परोक्षभूतानि सन्ति तदानीं क्रियावाचक धातोः लिट् अवगतं वा एवञ्च परोक्षत्वं कुत्र अन्वेति क्रियानुकूलसाधनेषु अन्वेति अवगतं वा इदानीं क्लेशः एव नास्ति क्रिया परोक्षा वा भवतु अपरोक्षा वा भवतु அப்படின்னு ஒரு व्यापाराविष्टानां क्रियानुकूलसाधनानामेव अत्र पारोक्ष्यम् अत्र इत्युक्ते परोक्षे इति सूत्रे पारोक्ष्यं विवक्षितम् अतः न उक्तदोषः एवञ्च किमायातम् एवम् अर्थे स्वीकृते तस्य भाष्यस्य अत्र सम्बन्धः एव नास्ति पश्यमृगोधावती इति भाष्यस्य सम्बन्धः द्वितीयपक्षे நான் இதை ஒன்று ஆள் விட்றா சாமி உன் பக்கமே வரவே இல்லைடா நான் அந்த பக்கம் போராட்டான்ற மாதிரி கிரியா பரோட்சம் புரிஞ்சுதா கிரியாவை பற்றியே நான் பேசலடாப்பா நான் கிரியா வியாபாராவிஷ்ட கிரியாவிஷ்ட கிரியா எதுனா சொல்லிக்கோங்க கிரியாவிஷ்ட சாதனானி யதா பரோக்ஷாணி சந்தி ததானி தாதிருஷ கிரியாவிஷ்ட परोक्षत्व विशिष्ट साधन निष्ठ क्रियावाचक धातोः परत्र लिट् लकारः புரியுதா தப்பு இருந்தால் சொல்ல அப்புறமா व्यापाराविष्टानां क्रियानुकूलसाधनानामेवात्र पारोक्ष्यं विवक्षितम् अतः नोक्तदोषः अयं पपाच इत्यादनुरोधात् व्यापाराविष्टानाम् इत्यपि वदन्ति अयं पपाच अयं पपाच सः पश्यतु अयं पपाच इति किमर्थं पपाच इत्युक्ते समच्छा पपाच इत्युक्ते एव अयं पपाच इत्येव पपाच इत्युक्ते एव देवदत्तः पपाच तर्हि अयम् इति किमर्थं प्रयुक्ते इति तत्र स्वारस्यं विद्यते पुरतः कश्चन तिष्ठति तं प्रदर्श्य अयं पपाच इति वदति संशयः सः पश्यतु यदि परोक्षत्वं कुत्र अन्वेति व्यापाराविष्टसाधने अन्वेति तर्हि अयं पपाच इति पुरतः यः विद्यते सोऽपि व्यापाराविष्टसाधनमेव परन्तु सः सन्निकृष्टः विद्यते सन्निकृष्टत्वादेव इदं शब्दः प्रयुज्यते अयम् इति
परन्तु पपाच इत्युक्ते अयं तावत् परोक्षभूतः इति परस्परं विरोधः यदि परोक्षभूतः तर्हि तस्य सन्निधिविषयत्वं न भवति सन्निधित्वं विद्यते सन्निकृष्टत्वं विद्यते इति कारणादेव इदं शब्दः प्रयुज्यते असन्निकृष्टत्वं विद्यते इति कारणादेव पपाच इति लिट् प्रयुज्यते परस्परं विरोधः कथम् एतत् सङ्गच्छते इति तस्य समाधानं वदति पश्यतु तत्र परोक्षत्वं तावत् केवलसाधनस्य न विवक्षितं व्यापाराविष्टत्वेन रूपेण यदा साधनम् अस्ति तदानीमेव एवञ्च इदानीं यद्यपि अयम् इत्यत्र इदं शब्दवाच्यः सन्निकृष्टः पदार्थः सः तावत् इदानीं कीदृशः नास्ति परोक्षविषयः नास्ति प्रत्यक्षविषयः एव तर्हि पपाच इति लिट् कथं संयुज्यते व्यापाराविष्टत्वेन रूपेण तस्य परोक्षत्वं व्यापार अनाविष्टत्वेन रूपेण तस्य प्रत्यक्षत्वम् एवञ्च अयम् इत्यपि सङ्गच्छते पपाच इत्यपि सङ्गच्छते एवञ्च तस्य एवमर्थः इदानीं सन्निकृष्टत्वेन योऽयम् इदं शब्दवाच्यः अस्ति सः व्यापाराविष्टत्वेन रूपेण मया मम अपरोक्षः आसीत् पाकव्यापाराविष्टत्वेन रूपेण पाकव्यापारावच्छिन्नत्वेन सः कीदृशः अपरोक्षः अवगतं वा அப்படின்னு அர்த்தம் அதனால அயம் பபாச்ச इत्यादि प्रयोगाः उपपद्यन्ते अयं पपाच इत्यादि अनुरोधात् पश्यतु अयं पपाच इति प्रयोगः विद्यते इति कारणात् व्यापाराविष्टानां साधनानाम् इति मया अर्थः वर्णितः கவனிச்சுக்கோ எல்லாம் அப்படி பண்ணனா நீ எப்படிடா व्यापाराविष्टानामेव परोक्षत्वम् इति कथं त्वया वर्ण्यतेன்னு கேள்வி கேட்பான் अयं पपाच इति प्रयोगानुरोधात् अपना अयं पपाच इति प्रयोगः सर्वत्र विद्यते इति निश्चित्य तस्य प्रयोगस्य उपपत्तये एवं समाधानम् एवम् इत्युक्ते व्यापाराविष्टानां साधनं புரிஞ்சுதா நாம் பாடம் நடத்தும்போது இப்படி பண்ணுவோம்டா பாடம் வந்து கிரந்தக்கார ரீதியாக மேலேருந்து கீழே வந்துடுவோம் கிரந்தக்காரர் கீழே இருந்தால் மேலே வந்திருப்பார் பர்வதோ மன்யமான் தூமான்னு சொல்லும்போது பர்வதோ மன்யமான் முதல்ல இருந்து தூமாத் பின்னாடி இருக்கு ஆனால் அவர் முதல்ல எதை பார்த்தாரு தூமத்தை பார்த்துட்டு தான் பர்வதோ மன்யமான் தீர்மானம் பண்ணார் அதனால் நம்ம ரெண்டும் எந்த பகுதி அது மாதிரி புரிஞ்சுக்கணும் அயம் பரோட்சமா அயம் வந்து அப்பரோட்சமாக இருக்கு அயம் பரோட்சா பிரத்யக்ஷம் பிரத்யக்ஷம் சப்தம் வரும் பபாச்சார்னும் போது எப்படா நீ அவன் வந்து அவனே வந்து அபரோக்ஷன் எப்படி சொல்கிறேன்னு பரோக்ஷன் எப்படி சொல்கிறேன்னு வியாபாரத்தோடு சேர்ந்து இருக்கக்கூடிய அவனை தான் நாங்கள் என்னன்னு சொல்கிறோமே தவிர பரோட்சம் சொல்லுமே தவிர வியாபாரம் இல்லாமல் அவன் வந்து பிரத்யக்ஷம் அப்போ அவன்கிட்ட இருக்கக்கூடிய சன்னிகிருஷ்டத்துவம் அப்படின்னா பிரத்யக்ஷத்துவம் வச்சுக்கோப்பா அப்போ அவன்கிட்ட சன்னிகிருஷ்டத்துவம் இசி கொண்டு பிரத்யக்ஷத்துவம் அப்போ பிரத்யக்ஷத்துவம் मनसि निधाय अयमिति प्रयोगः व्यापाराविष्टत्वेन रूपेण सः तावत् असन्निकृष्टः इति कारणात् இவனை தெரியும் அவன் சமைச்சுட்டு போது எனக்கு தெரியும் பசங்க நம்ம பசங்க கட்டிக்காரன் தெரியுமா என்னடா அவன் திருநானவடா சார் அவன் எனக்கு தெரியும் திருநானா இல்லையா எனக்கு தெரியாது சார் எல்லாம் கட்டிப்பா ஒன்று கூட வாங்க முடியாது பசங்கள்ட்ட இருந்துட்டா कथं तर्हि व्यातेने किरणावलीमुदयनः इति स्वप्रियायाः स्वप्रत्यक्षत्वादिति चेत् असङ्गतमेव वोट् किरणावलिன்னு ஒரு ग्रन्थ किरणावली इति एकः ग्रन्थः तस्य उदयनाचार्यः इति तस्य मङ्गलश्लोके एवं प्रयोगः अस्ति व्यातेने किरणावलीम् उदयनः श्लोकं कः लिखति उदयनः लिखति इत्युक्ते अहं शब्दवाच्यः व्यातेने इत्युक्ते अहम् अलिखम् अहम अलिखम ना एळुदन अहम अलिखम इत्युक्ते साधु व्यातेने इत्युक्ते लिट् प्रयोगः लिट् कदा भवति परोक्षे तर्हि स्वक्रियां நான் பண்ணனா சில பேர் சொல்லுவாங்கம்மா இந்த பைத்தியம் தான் எல்லாம் எல்லாம் எழுதிச்சுன்னு உலகம் பேசுதுமா இவன் அந்த அளவுக்கு வினயமா தாங்களப்பா இவனா ஒருத்தவங்க தான் ஒரு சுவாமியார் வந்து எனக்கு 80 வயசு ஆச்சுன்னு இவாள்லாம் சொல்கிறான்னா என்னடா உனக்கு 80 வயசு ஆச்சு உனக்கு ஃப்ரீயாடா வினயமாக சொல்கிறானா வினயத்துக்கு அளவு இல்லை அது மாதிரி அவர் என்ன பண்ணிட்டாரு உதயனாச்சாரியராகிய நான் கிரணாவளியை எழுதினேனா அப்படின்ட்டார் व्यातेने इति कः प्रयोगः लिट् प्रयोगः सः व्यातेने किरणावली मुदयनः इति अयं प्रयोगः कथं साधुः
स्वक्रियायाः स्वप्रत्यक्षत्वात् स्वक्रिया सदा स्वप्रत्यक्षा एव भवति स्वक्रिया स्वपरोक्षा न भवति यदि स्वक्रिया व्यातनयनक्रिया तनुविस्तारे कारणं नोच्చుకో एवञ्च व्यातनयनक्रिया यदि स्वपरोक्षा यदि स्वपरोक्षा परोक्षा एव न भवति सा तर्हि यदि परोक्षा न भवति अपि तु प्रत्यक्षा भवति तर्हि परोक्षे यः लिट् सः न भवति परन्तु लिट् प्रयुक्तः कथम् इति पृच्छति कथं तर्हि व्यातेने किरणावलीमुदयनः इति स्वक्रियायाः स्वप्रत्यक्षत्वात् निमातिशुलुको स्वक्रियायाः स्वप्रत्यक्षत्वात् व्यातेने किरणावलीमुदयनः इति कथं प्रयोगः न अभिशुलुको असङ्गतमेव अंटाరు ఒరే అడి వ్యాస